दशकम् 76 उद्धवदूत्यम् सान्दीपनिमतचतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वम् सकमुसलिना सर्वविद्याम् गृहीत्वा पुत्रम् नष्टम् यमनिलयनात् आवृतम् दक्षिणार्थम् दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम् स्मृत्वा पशुपसुदृशः प्रेम भारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवम् तम् किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासाम् भक्त्युद्रेकम् सकलभुवने दुर्लभम् दर्शयिष्यन् त्वन्माहात्म्य प्रतिमपिशुनम् गोकुलम् प्राप्य सायम् तद्वार्ताभिः बहुसरमयामास नन्दम् यशोदा प्रातर्दृष्ट्वा मणिमयरतम् शङ्किता पङ्कजाक्षः श्रुत्वा प्राप्तम् भवदनुचरम् तत्तकार्या समीयुः दृष्ट्वा चैनम् त्वदुपमलसत् वेशभूषाभिरामम् स्मृत्वा तव विलसितान् उच्चकैस्तानि तानि रुद्धलापा कथमपि पुनः गद्गदाम् वाचमूचुः सौजन्यादीन् निजपरविदाम् अप्यलम् विस्मरन्त्यः श्रीमन्तिम् त्वम् पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशाम् आहरेणातपाया आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानाम् कुहकवचसाम् विस्मरे कान्तकावा रासक्रीडा लुलितललितम् विश्लतत्केशपाशम् मन्दोद्भिन्न श्रमजलकणम् लोभनीयम् तदङ्गम् कारुण्याब्दे सकृदभिसमालिङ्गितुम् दर्शयेति प्रेमोन्मादात् भुवनमदन तत्प्रिया स्वाम् विलेपुः एवम् प्रायैर्विवशवचनैर् आकुला गोपिकास्ताः तत्सन्देशै प्रकृतिमनयत् सोत्तविज्ञानगर्भैः भूयस्ताभिः मुदितमतिभिः तन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि तत्प्रोद्गानैः सहितमनिशम् सर्वतो गेहकृत्यम् त्वद्वार्तैव प्रसरति मितः सैव चोत्स्वापलापा चेष्टाप्राय त्वदनुकृतयः त्वन्मयम् सर्वमेवम् दृष्ट्वा तत्र व्यमुगदधिकम् विस्मयात् उद्धवोऽयम् राधाया मे प्रियतममिदम् मत्प्रियैवम् ब्रवीति त्वम् किम् मौनम् कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थम् वादैः अरमयदयम् त्वत्प्रियामुत्पलाक्षी येष्यामिद्रात् अनुपमगमनम् केवलम् कार्यभारात् विश्लेषेऽपि
स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्यात् इति तव गिरा सोकरो निर्व्यतास्था एवं भक्तिः सकलभुवने नेचिता न श्रुता वा किं शास्त्रौघै किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतम् गोकुलात् उद्धवं तम् दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयोगात् गोपिका जीवनस्मरणम् गोविन्द गोविन्द।